शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ वक्रतुण्डाय विद्महे शूर्पकर्णाय धीमहि तन्नो दन्तिः प्रचोदयात्। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टकं नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशिं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसंयम्यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं वरम्। वक्रतुण्डं महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सुमुखैश्चैकदन्तश्च कपिलो गजगन्नकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्धपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। ॐ गं गणपतये नमः। ॐ श्रीं श्रीं नमः। मङ्गलं गणनाथाय मङ्गलं हरिसूनवे मङ्गलं विघ्नराजाय विग्रहश्रेष्ठुर मङ्गलं